मङ्गलं देशिकेन्द्राय यमिनां चक्रवर्तिने पराशक्तिस्वरूपिण्यै देवी भवतु मङ्गलम्। सत्यसन्धस्य भक्तस्य क्षुधिरामस्य सूर्णवे गदाधराय मेदिन्यामवतीर्णाय मङ्गलम्। गदाधर तु नाम्ने च भक्त्या वेष्टितचेतसे अनादृतान्यविद्याय मङ्गलम् ब्रह्मचारिणे। भवकारणदक्षाय सन्निधो दक्षिणेश्वरे अपूर्वकालिका पूजा निरतायास्तु मङ्गलम्। मथुरानाथ विश्वासदेवानिर्वृतचेतसे तपश्चरणशीलाय योगीशायास्तु मङ्गलम्। तारकौर्याजसन्दिष्टसर्वाम्नाय सुवर्त्मने सर्वतन्त्रस्वतन्त्राय नित्यसिद्धाय मङ्गलम्। तपसि ब्रह्मचर्ये दया स्वस्य सहधर्मिणी तस्याः श्रीशारदा देव्या भद्रे भवतु मङ्गलम्। दोदापुरीयति प्राप्तचरमाश्रमहेतुके समाधौ निर्विकल्पाख्ये सुदीर्घस्थाय मङ्गलम्। हिताय मातुरादेशात् जगदुद्धारकारणात् पूर्णाहन्ता स्थितौ भावमुखे भवतु मङ्गलम्। पश्यते मातरं स्त्रीषु हृत्पिण्डं काञ्चने तथा सर्वभूतेषु च ब्रह्मा मायातीताय मङ्गलम्। तदारोपि विरक्तानां यतीनां पुरतस्तु यः सदाशिवस्वरूपाय तस्मै भवतु मङ्गलम्। ब्रह्मानन्दादिसच्चिष्यगणपूज्यपदायते तेषु दीप्तात्मबोधाय परहंसाय मङ्गलम्। गर्जद्वेदान्तसिंहेन विवेकानन्दरूपिणा अपात्तनिग्राभूर्येण कारिता तस्य मङ्गलम्। संसारसागरोत्तारसेतुभूताङ्घ्रिरेणवे गुरवे सर्वलोकानां रामकृष्णाय मङ्गलम्। ॐ स्थावकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय मङ्गलम्। मङ्गलं गुरुदेवाय देव्यै मात्रे च मङ्गलम्। मङ्गलं भक्तवन्देभ्यः सर्वलोकाय मङ्गलम्। मङ्गलं भक्तवन्देभ्यः सर्वलोकाय